स्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। न भूमिर्न तोयं न तेजो न वायुः न खं नेन्द्रियो वा न तेषां समूहः। अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वशिष्ठः शिवः केवलोऽहम्। अग्रे पश्यामः। ननु वस्तुनि विकल्पासंभवात् कथं परस्परविरुद्धमतप्रामाण्यम्। तस्मात् किमत्र हेयं किम् उपादेयम् इति चेत्। इदानीं पूर्वपक्षी चोदयति जीवेश्वर भेदव्यवस्थाम् अधिकृत्य केचन पक्षाः अस्माभिर्दृष्टाः। एते सर्वेपि पक्षाः वेदान्तिभिः उच्यमानाः एव सन्ति। अत्र यदि सर्वेपि पक्षाः वेदान्तसम्मताः भवन्ति तर्हि सोऽपि पक्षः साधुः अयमपि पक्षः साधुः इति विकल्पः स्यात्। यदि सः पक्षः इष्यते तर्हि सः पक्षः एव अस्तु, यदि अयं पक्षः भवता इष्यते तर्हि अयं पक्षः एव अस्तु इति विकल्पः उक्तो भवति। यदि भवता आभासवादः इष्यते तर्हि आभासवादं स्वीकरोतु, यदि प्रतिबिम्बवादः इष्यते तर्हि प्रतिबिम्बवादं स्वीकरोतु इति विकल्पः उक्तः इव भाति। किन्तु वस्तुनि विकल्पो न संभवति, क्रियायां विकल्पः संभवति।
शास्त्रोक्ताः अपि क्रियाः कर्तुम् अकर्तुम् अन्यथा वा कर्तुं शक्यन्ते। शास्त्रं वदति अग्निहोत्रं यजेत इति। अग्निहोत्रेण यजेत इति विधिरस्ति। इदानीं बहवो जनाः न कुर्वन्ति, अकर्तुं शक्यते। प्रायः केचन कुर्वन्ति, कर्तुं शक्यते, केचन अन्यथा कुर्वन्ति। आधुनिकं किञ्चित् अग्निहोत्रम्। एवं कर्तुम् अकर्तुम् अन्यथा च कर्तुं शक्यते क्रियायां। किन्तु वस्तुनि तादृशः विकल्पो न सम्भवति। यदि मम पुरतः एकं पुस्तकं वर्तते चेत् तत्र विकल्पः नास्ति। अहम् इदं पुस्तकं पुष्पत्वेन इच्छामि, कश्चन अन्यः इदमेव पुस्तकं फलत्वेन इच्छति, तर्हि सः इदं फलम् इति ब्रूयात्। एवं विकल्पो न सम्भवति। यदि पुस्तकं वर्तते तर्हि तत् पुस्तकम् इत्येव वक्तव्यं भवति। कश्चन फलम् इति वदति तदपि साधु, कश्चन अन्यत् किञ्चिदिति वदति तदपि साधु। एवं न भवितुमर्हति। वस्तुनि विकल्पो न सम्भवति। इदानीं किं भवति, वेदान्ते ईश्वरः कः इत्युक्ते कश्चन वादी वदेत् ईश्वरः मायायां प्रतिबिम्बितं चैतन्यम् इति कश्चन वदति। कश्चन वदति बिम्बचैतन्यम् ईश्वरः न तु प्रतिबिम्बचैतन्यम्। एवं प्रक्रियासु भेदो वर्तते। कश्चन अन्यत् किञ्चित् ईश्वरं वदति, कश्चन अन्यत् किञ्चित् ईश्वरं वदति। एवं ईश्वर विषये भेदः वर्तते, तथैव जीव विषये अपि भेदः वर्तते। एवं रीत्या यदि सर्वेपि पक्षाः प्रामाणिकाः इति स्वीक्रियन्ते तर्हि किं भवति, वस्तुनि विकल्पः स्वीकृतो भवति। किन्तु वस्तुनि विकल्पः न सम्भवति इत्यतः पूर्वोक्तेषु पक्षेषु कः पक्षः साधु, कः पक्षः प्रामाणिकः, कश्चन एकः एव पक्षः साधु भवितुमर्हति। अन्ये सर्वेपि पक्षाः हातव्याः भवन्ति। तदेव पूर्वपक्षी चोदयति वस्तुनि विकल्पासंभवात्। वस्तुनि विकल्पः न संभवति। तस्मात् कथं परस्पर विरुद्ध मत प्रामाण्यम्। एतेषां परस्पर विरुद्धानाम् आभासवादादीनां प्रामाण्यं कथं भवितुमर्हति। सर्वाण्यपि मतानि प्रामाणिकानि न भवितुमर्हन्ति। तस्मात् किमत्र हेयम्। सर्वे अपि पक्षाः प्रामाणिकाः भवितुं नार्हन्ति इत्यतः
कश्चन पक्षः उपादेयो भवति, अन्ये सर्वेपि पक्षाः हेयाः भवन्ति, त्यक्तव्याः भवन्ति इत्यतः पूर्वपक्षी चोदयति किमत्र हेयम्, अत्र नाम एषु पक्षेषु आभासवादादिषु, तत्र आभासवादे अपि केचन भेदाः सन्ति। कश्चन जहल्लक्षणा पक्षः वर्तते, कश्चन भागत्यागलक्षणा पक्षः वर्तते। एवं बहवो पक्षाः सन्ति। एषु किं हेयं, किम् उपादेयं, कः पक्षः उपादेयः, कः पक्षः प्रामाणिकः इति वक्तव्यं भवति इति पूर्वपक्षिणः मतम्। को पक्षः प्रामाणिकः इति। किन्तु इदानीं सिद्धान्ती कञ्चित् एकं पक्षम् एव प्रामाणिकत्वेन गृहीतुं नेच्छति। सर्वेप्येते पक्षाः प्रामाणिकाः एव इति सिद्धान्ती प्रदर्शयितुमिच्छति। वेदान्ते बह्व्यः प्रक्रियाः सन्ति। तासु प्रक्रियासु एका एव काचन प्रक्रिया साधु इति केनचित् वक्तुं न शक्यते। सर्वाः अपि प्रक्रियाः अस्माभिरङ्गीक्रियन्ते। एताः सर्वाः अपि प्रक्रियाः अद्वैतज्ञाने उपयुक्ता भवन्ति। अद्वितीयस्य ब्रह्मणः ज्ञाने साधनानि भवन्ति। एताः सर्वाः अपि प्रक्रियाः। तस्मात् सिद्धान्तरीत्या एतेषु एका प्रक्रिया उपादेया, अन्याः त्यक्तव्या इति सिद्धान्तिनः अभिप्रायो नास्ति। तदेव सिद्धान्ती प्रदर्शयति। अत्र यद्यपि एषु पक्षेषु विकल्पम् अङ्गीकुर्मश्चेदपि दोषः नास्ति इति सिद्धान्ती प्रदर्शयति। क एवमाह वस्तुनि विकल्पो न संभवतीति। पूर्वपक्षिणा किमुक्तं? वस्तुनि विकल्पो न संभवति इति। इदानीं सिद्धान्ती पृच्छति एवं कः आह, कः एवम् उक्तवान्? वस्तुनि विकल्पः न संभवति इति केनोक्तं? वस्तुन्यपि विकल्पः संभवत्येव। वस्तुनि विकल्पः संभवति इत्यभिप्रायः। कुत्र विकल्पः संभवति? स्थाणुर्वा पुरुषो वा राक्षसो वा इत्यादि विकल्पस्य वस्तुन्यपि दर्शनात्। मंदान्धकारे अग्रे किंचित् वस्तु तिष्ठति। कश्चन स्थाणुः अग्रे तिष्ठति, स्तंभः तिष्ठति। तदा अस्माकम् एवं शंका जायते, एवं संशयो जायते, स्थाणुर्वा पुरुषो वा राक्षसो वा इति एकस्मिन्नेव वस्तुनि पुरतो दृश्यमाने, पुरतः अस्पष्टं दृश्यमाने एकस्मिन्नेव वस्तुनि एते त्रयः विकल्पाः, त्रयः पक्षाः संभवन्ति। स्थाणुर्वा पुरुषो वा राक्षसो वा एवं विकल्पो भवति। वस्तुन्यपि विकल्पस्य दर्शनादिति।
नाम वस्तुनि विकल्पमात्रं न संभवति इति वक्तुं न शक्यते, किन्तु तस्य विकल्पस्य प्रामाणिकत्वं भवति वा इति चेत् तत्तु न भवति। स्थाणुर्वा पुरुषो वा राक्षसो वा इति यः विकल्पः अस्ति, अयं विकल्पः प्रमा नास्ति। प्रमा नाम यथार्थज्ञानं। वस्तुनि यो विकल्पो भवति सः यथार्थज्ञानं न भवितुमर्हति, किन्तु विकल्पमात्रं तु भवति इत्यभिप्रायः। इदानीं पूर्वपक्षी भूयोऽपि वदति अतात्विकी सा कल्पना पुरुषबुद्धिप्रभवा इयं तु शास्त्रीया जीवेश्वर विभागादिव्यवस्था इति चेत् सा कल्पना नाम स्थाणुर्वा पुरुषो वा इति वस्तुनियो विकल्पः प्रदर्शितः, सा कल्पना सः विकल्पः वस्तुनि दृश्यमानः विकल्पः कल्पना, न तो प्रमा, न तो यथार्थज्ञानं। संशयः यथार्थज्ञानं न भवति। तत्र ज्ञाने त्रिविधं ज्ञानमुच्यते। कश्चन ज्ञानः प्रमा इति। प्रमा नाम यथार्थज्ञानम्। अपरं ज्ञानं भ्रमः इति। भ्रमः नाम अयथार्थज्ञानम्। अपरं संशयः इति। संशयः प्रमा इति न स्वीक्रियते। तस्मात् सा कल्पना अतात्विकी, तात्विकी न भवति। वस्तुगत्या अयं स्थाणुः च भवितुमर्हति, पुरुषः च भवितुमर्हति, एवं विकल्पः नास्ति। पुरुषबुद्धिप्रभवा। कस्मादियम् अतात्विकी इति चेत् पुरुषबुद्धिप्रभवा। अयं विकल्पः, संशयात्मकोऽयं विकल्पः पुरुषबुद्धिप्रभवः, नाम प्रमाणजन्यं न भवति इत्यर्थः। यदि प्रमाणेन किंचित् वस्तु ज्ञायते तर्हि सा प्रमा भवितुमर्हति, किन्तु अयं विकल्पः प्रमाजन्यो न भवति, न प्रमाणजन्यो न भवति। पुरुषबुद्धिप्रभवः, पुरुषबुद्धिकल्पितः इत्यर्थः। अस्माकं बुद्ध्या केवलं कल्पितोऽयं विकल्पः, किन्तु जीवेश्वर व्यवस्था विषये ये विकल्पाः, ये पक्षाः प्रदर्शिताः, ते पुरुषबुद्धिप्रभवा न भवितुमर्हन्ति। ते तु शास्त्रीयाः। इयं तु शास्त्रीया, इयं कल्पना नाम जीवेश्वर पक्षाणां कल्पना शास्त्रीया। जीवेश्वर विभागादिव्यवस्था, इयं जीवेश्वर विभागादिव्यवस्था या पूर्वमुक्ता सा शास्त्रीया। नाम सर्वेपि पक्षाः शास्त्रप्रमाणम् अवलम्ब्य उक्ताः भवन्ति। यद्यपि यः कोऽपि भवेत्, आभासवादी वा प्रतिबिम्बवादी वा, स्वकीयं पक्षमुपस्थापयितुं सः श्रुतिवाक्यं वा
स्मृतिवाक्यं वा प्रमाणत्वेन प्रदर्शयेत्। नाम श्रुतिप्रमाणं शास्त्रप्रमाणम् अवलम्ब्य एव एते सर्वेपि वादाः प्रस्तुताः सन्ति। तस्मात् इयं तु शास्त्रीया जीवेश्वर विभागादिव्यवस्था इति चेत् एवं पूर्वपक्षी चोदयति। अस्य एतेषां पक्षाणां शास्त्रीयत्वात् तेषु विकल्पः न भवितुमर्हति इत्यभिप्रायः। इदानीं सिद्धान्ती समाधत्ते। आदौ सिद्धान्ती उपहसन् वदति, नूनम् अतिमेधावी भवान् भवान् अतिमेधावी, न केवलं मेधावी किन्तु अतिमेधावी इत्ययम् उपहासः। वस्तुगत्या मेधावी नास्ति इत्यभिप्रायः। अत्र सिद्धान्तिनः अभिप्रायः अस्माभिरादौ अवगन्तव्यः। एते सर्वेपि पक्षाः अस्माकं सम्मताः एव सन्ति। तत् कुतः इति चेत् एषु पक्षेषु वेदान्तस्य अतीव आदरो नास्ति। तत् कस्मादिति चेत् वेदान्तस्य यत् मुख्यं तात्पर्यं वर्तते, यत् मुख्यः तात्पर्यविषयो वर्तते, सः अद्वैतमेव, अद्वितीयं ब्रह्म एव वेदान्तस्य मुख्यः तात्पर्यविषयः। किन्तु तस्य अवगमनार्थम् अप्रधानभूतं किञ्चित् अपेक्षितं भवति। अद्वितीयस्य अवगमने साधनभूताः केचिदन्ये अंशाः अपेक्षिताः सन्ति। तेषु वेदान्तस्य मुख्यं तात्पर्यं नास्ति इत्यतः तेषु विकल्पः संभवति। तद् यथा कथञ्चित् स्वीक्रियताम्, तत्र अस्माकं कापि हानिर्नास्ति इत्यभिप्रायः। पश्यतु, अद्वितीयात्मतत्त्वं हि प्रधानं फलवत्वात् अज्ञातत्वाच्च प्रमेयं शास्त्रस्य प्रधानं प्रमेयं नाम मुख्यतात्पर्यविषयः कः इति चेत् जीवः वा ईश्वरो वा न भवन्ति। प्रधानं प्रमेयं तु अद्वितीयात्मतत्त्वं। जीवेश्वर विभागादि रहितम् अद्वितीयम् आत्मतत्त्वम्। यत्र द्वैतं नास्ति तदेव वेदान्तस्य प्रधानं प्रमेयं, शास्त्रस्य प्रधानं प्रमेयम्। एतत् प्रधानं प्रमेयम् इति कथमुच्यते इति चेत् तत्र हेतुद्वयं प्रदर्श्यते, फलवत्वाद् अज्ञातत्वाच्च। फलवत्वात् अज्ञातत्वात् इति हेतुद्वयम् अत्र प्रदर्श्यते। वस्तुगत्या तत्र षड्लिङ्गानि सन्ति। उपक्रमादि षड्लिङ्गानि इत्युच्यते। उपक्रमोपसंहारः, अभ्यासो पूर्वता फलम्,
अर्थवादोपपत्ति च लिंगम तात्पर्य निर्णये इति षट् तात्पर्य निर्णायक लिंगानि सन्ति। येषु लिंगेषु प्रधानभूते द्वे लिंगे अत्र प्रदर्शिताः फलवत्वात् अज्ञातत्वात् इति। फलवत्वात् इति षड्लिंगेषु अन्यतमः फलम् इति लिंगं वर्तते। अपूर्वता फलम् अपूर्वता फलम् इत्येतद्वयमेव अत्र उच्यते। अत्र अज्ञातत्वात् इत्युक्ते अपूर्वता इति लिंगं प्रदर्शितं भवति। फलवत्वात् इत्युक्ते फलम् इति लिंगं प्रदर्शितं भवति। फलवत्वात् अज्ञातत्वात् अज्ञातत्वात् नाम प्रमाणान्तरेण अगम्यत्वात् इत्यर्थः। प्रमाणान्तरैः ज्ञातुं न शक्यते। यत् प्रमाणान्तरैः ज्ञातुं न शक्यते तत् अज्ञातम् अपूर्वः अपूर्वम् इत्युच्यते। अद्वितीयात्मतत्त्वं प्रमाणान्तरैः ज्ञातुं न शक्यते, प्रत्यक्षादिभिः अन्यैः प्रमाणैः ज्ञातुं न शक्यते। अपि च अद्वितीयात्मतत्त्वज्ञानं फलवत् भवति। तस्मात् तत्रैव वेदान्तस्य प्रधानं तात्पर्यं वर्तते। जीवेश्वर व्यवस्थादिषु वेदान्तस्य प्रधानं तात्पर्यं नास्ति, तत्तु गौणम् अप्रधानं भवति। तस्मात् अग्रे पश्यामः। जीवेश्वर विभागादिकल्पनास्तु पुरुषबुद्धिप्रभवाः अपि शास्त्रेण अनूद्यन्ते। तत्त्वज्ञानोपयोगित्वात् जीवेश्वर विभागादिकल्पनाः एते वस्तुगत्या अज्ञाताः न सन्ति। प्रमाणान्तरैः अवेद्याः न भवन्ति। जीवेश्वर विभागादिकल्पनाः पुरुषबुद्धिप्रभवाः नाम एते सर्वेपि पुरुषैः कल्प्यमानाः भवन्ति। जीवः ईश्वरः एतत् सर्वं तु पुरुषाणां कल्पना वर्तन्ते। नाम अज्ञानेन कल्पिताः खलु। एते सर्वेपि भेदाः अज्ञानेन कल्पिताः सन्ति। तस्मात् ते शास्त्रस्य प्रमेयाः न भवितुमर्हन्ति। ते केवलं शास्त्रेण अनूद्यन्ते। यदि शास्त्रं जीवम् अधिकृत्य वा ईश्वरम् अधिकृत्य वा जगत् अधिकृत्य वा किञ्चित् वदति चेत् तत्सर्वम् अनुवादः। अस्माभिः यत् कल्पितं पूर्वमेव तस्य अनुवादः शास्त्रेण क्रियते। यथा कर्मकाण्डे विधयः सन्ति। स्वर्गकामो यजेत इति विधिर्वर्तते। अत्र स्वर्गकामत्वं शास्त्रेण विधीयते वा इति चेत् शास्त्रेण स्वर्गकामत्वं न विधीयते। भवता स्वर्गकामेन भवितव्यम् इति शास्त्रेण नोच्यते। स्वर्गे कामः
सहजा वर्तते, अस्माकं मनसि उद्भवति। यदि तादृशं किञ्चित् स्थानं वर्तते तत्र मया गन्तव्यम् इति इच्छा अस्माकं मनसि सहजतया जागर्ति, तद्विधातव्यं न भवति। किन्तु यदा शास्त्रं वदति स्वर्गकामो यजेत इति, तदा स्वर्गकामत्वं तु शास्त्रेण अनूद्यते। यत् पुरुषैः पूर्वमेव पुरुषाणां जनानां मनसि यत् जातं स्वर्गकामत्वं, तत् शास्त्रेण अनूद्यते। तथैव यजेत इति क्रिया विधीयते इति चेत् तत्र शास्त्रेण कर्तृत्वं प्रतिपाद्यते किम्? कदाचित् पूर्वमीमांसकः एवं वदेत्, यजेत इति शास्त्रेण उक्तम् इत्युक्ते कर्तृत्वं सत्यम् इति शास्त्रेण प्रतिपाद्यते इति वक्तुं शक्यते। किन्तु वस्तुगत्या शास्त्रेण कर्तृत्वं न प्रतिपाद्यते। यजेत इत्यत्र कस्यचित् कर्तृत्वम् अस्ति इत्यत्र शास्त्रस्य तात्पर्यं नास्ति। किन्तु अस्माकम् अज्ञानात् यत् कर्तृत्वं पूर्वमेव प्राप्तं तस्य अनुवादः शास्त्रेण क्रियते। पूर्वमेव प्राप्तं कर्तृत्वम् अनूद्य काचन क्रिया शास्त्रेण विधीयते। अपि च द्वैतम् अपि शास्त्रेण अनूद्यते। यदा क्रियाविधिः कर्मविधिर्भवति, कर्मविधि बलात् कश्चन एवं चिन्तयेत्, शास्त्रं कर्माणि विधत्ते इत्युक्ते शास्त्रैः द्वैतं प्रतिपाद्यते इति कश्चन चिन्तयेत्। किन्तु वस्तुगत्या तथा नास्ति। कर्मकाण्डे द्वैतस्य प्रतिपादनं नास्ति। द्वैतं सत्यम् इति कर्मकाण्डेन कदापि नोच्यते। किन्तु कर्मकाण्डे ये विधयः सन्ति ते सर्वेपि विधयः क्रियाकारकभेदम् आश्रित्य एव स्वात्मसत्तां लभन्ते। क्रियाकारकभेदं विना कश्चन विधिः कस्यचित् विधेरनुष्ठानं न कर्तुं शक्यते। एवं चेत् शास्त्रेण कर्मकाण्डेन द्वैतं विधीयते वा, नाम द्वैतं प्रतिपाद्यते वा तात्पर्यत्वेन इति चेत् न। यत् पूर्वसिद्धं द्वैतम्, अस्माकम् अज्ञानात् सिद्धं यद्द्वैतं वर्तते, अज्ञानकल्पितं यद्द्वैतं वर्तते, तद्द्वैतम् अनूद्य शास्त्रेण कर्माणि विधीयन्ते। तथैव अत्रापि अज्ञानकल्पितं जीवेश्वरभेदादिकं शास्त्रेण अनूद्यते इत्याशयः। अपि शास्त्रेण अनूद्यन्ते, पुरुषबुद्धिप्रभवाः अपि शास्त्रेण अनूद्यन्ते। जीवेश्वरभेदः, जीवेश्वरादिभेदः विभागः पुरुषबुद्धिकल्पिताः नाम अज्ञानकल्पिताः इत्यर्थः। ते सर्वेपि शास्त्रेण अनूद्यन्ते। तत्त्वज्ञानोपयोगित्वात् कस्माद् अनूद्यन्ते
इति चेत् तत्त्वज्ञानोपयोगित्वादनूद्यन्ते। जीवेश्वर भेदम् अनूद्य ततः परं तत्त्वज्ञानं प्रतिपाद्यते इति। तत्र जीवेश्वर विभागे शास्त्रस्य मुख्यं तात्पर्यं नास्ति इत्यवगन्तव्यम्। अपि च जीवेश्वर विभागज्ञानेन किञ्चित् फलं नास्ति। जीवः अन्यः ईश्वरः अन्यः इति ज्ञानेन किञ्चित् फलमस्ति वा? फलं तु नास्ति। द्वैतज्ञानेन किञ्चित् फलं नास्ति। तस्मात् ये जीवेश्वर विभाग बोधकानि यानि वाक्यानि सन्ति तानि वाक्यानि अफलानि भवन्ति। जीवेश्वर विभाग बोधकानि वाक्यानि शास्त्रे दृश्यमानानि अफलानि भवन्ति। तेषां फलं स्वतः फलं किञ्चित् नास्ति। तस्मात् अयं कश्चन न्यायो वर्तते शास्त्रे। फलवत् सन्निधौ अफलं तदंगम इति न्यायात्। फलवत् सन्निधौ शास्त्रेषु बहूनि वाक्यानि सन्ति। तेषु वाक्येषु एकं प्रधानभूतं वाक्यं वर्तते। तत्र प्रधानभूतं वाक्यं किम् इति चेत् यत् फलवत् अर्थं बोधयति। यद्वाक्यं स्वतः फलवदर्थं बोधयति, नाम स्वातन्त्र्येण फलवदर्थं बोधयति, तद्वाक्यं प्रधानं भवति, नाम अंगी इति वक्तुं शक्यते। अंगीभूतं वाक्यं भवति, प्रधानं भवति। किन्तु तत्सन्निधौ नाम तस्य समीपे तस्मिन्नेव प्रकरणे पठितानि अन्यानि वाक्यानि ते सर्वेपि स्वतंत्र फलवन्ति न भवेयुः। नाम तेषां स्वतंत्र फलवत्वं न स्यात्। नाम तैः प्रतिपाद्यमानः अर्थः स्वतंत्र फलवान् न स्यात्। तेषां फलवत्वं प्रधानवाक्ये प्रधान साधनम् आश्रित्य तेषां फलवत्वं स्यात्, न तु स्वतन्त्रतया फलवत्वं। तस्मात् तानि साधनानि नाम अप्रधानवाक्यैः प्रतिपाद्यमानानि साधनानि ते अंगानि भवन्ति। नाम यस्य फलं वर्तते तस्य अंगभूतानि तानि अन्यानि भवन्ति। फलवत् सन्निधौ अफलं तदंगम यथा दर्शपूर्णमासादेः प्रयाजादिकम्। अत्र दृष्टान्तः कश्चन दृष्टान्तः उच्यते। कर्मकाण्डे दर्शपूर्णमासः इति कश्चन यागो वर्तते। दर्शपूर्णमासयोः फलं तु उक्तं, तस्य फलं वर्तते, स्वतन्त्रं फलं वर्तते। किन्तु तत्सन्निधौ अन्यानि कानिचन कर्माणि पठितानि वर्तन्ते।
प्रयाजादीनि प्रयाजः अनुयाजः इति काश्चन क्रियाः उक्ताः वर्तन्ते, यागाः उक्ताः वर्तन्ते। तेषां स्वतन्त्रतया फलं नोक्तं प्रयाजादीनां। तदा किं ज्ञायते इति चेत् प्रयाजादयः दर्शपूर्णमासस्य अंगानि इति। नाम यस्य स्वतन्त्रं फलं नास्ति तत् तत्सन्निधौ पठितस्य स्वतन्त्रफलवतः साधनस्य अंगं भवति इत्यवगन्तव्यम्। एवम् एवं कश्चन न्यायः मम तत्र जैमिनीसूत्रे अयं न्यायः उक्तो वर्तते पूर्वमीमांसाशास्त्रे। अयमेव न्यायः अत्र वेदान्तेऽपि स्वीकर्तुं शक्यते। वस्तुगत्या प्रायः पूर्वमीमांसाशास्त्रे प्रसिद्धाः बहवो न्यायाः अत्रापि स्वीक्रियन्ते। यदा वयं वेदान्तस्य तात्पर्यं निर्णीमः तदापि तस्य प्रयोगो भवति। भ्रमसिद्धस्यापि श्रुत्या अनुवाद संभवात्। जीवेश्वर भेदस्तु भ्रमसिद्धः। कदाचित् भ्रमसिद्धस्यापि श्रुत्या अनुवादः क्रियते। भ्रमसिद्धः श्रुत्या न प्रतिपाद्यते, तात्पर्यत्वेन न प्रतिपाद्यते, किन्तु यदि भ्रमसिद्धः कश्चन अर्थः श्रुत्या उच्यते चेत् सः अनुवादो भवति। यथा कर्मकाण्डे द्वैतस्य अनुवादः क्रियते। कर्तृत्वस्य भोक्तृत्वस्य, कर्तृत्व भोक्तृत्वे अपि वस्तुगत्या भ्रमसिद्धे एव, किन्तु तयोः अनुवादः क्रियते। कस्यचित् साधनस्य विधानार्थं कर्तृत्वादीनां क्रियाकारकभेदस्य च अनुवादः यथा यथा कर्मकाण्डे क्रियते तथैव अत्रापि भ्रमसिद्धस्य जीवेश्वर भेदस्य अनुवादः श्रुत्या क्रियते इत्यतः तेषु वेदान्तस्य तात्पर्यं नास्ति इति सम्यक् अवगन्तव्यम्। यत्र वेदान्तस्य तात्पर्यं नास्ति तत्र विकल्पः स्वीक्रियते चेदपि कोऽपि दोषः नास्ति। किन्तु यत्र यत् वेदान्तस्य प्रधानभूतं प्रधानभूतो तात्पर्यविषयः तत्र विकल्पः न सम्भवति। एतेन द्वैतेन अद्वैतज्ञानस्य बाधो निरस्तः। इदानीं प्रासंगिकं किञ्चिदुच्यते। अत्र कश्चन एवं चिन्तयेत्, यानि प्रमाणानि सन्ति तेषु प्रत्यक्षं बलवत् प्रमाणं भवति। प्रत्यक्षेण किं सिद्ध्यति इति चेत् द्वैतं सिद्ध्यति।
प्रत्यक्षेण तु द्वैतमेव ज्ञायते, किन्तु शास्त्रेण वेदान्तशास्त्रेण अद्वैतं बोध्यते। एवं सति द्वैतेन नाम प्रत्यक्षसिद्धेन द्वैतेन अद्वैतस्य बाधः कुतो न स्यात् इति कस्यचित् आशंका स्यात्। शास्त्रं तु अद्वैतं वदति, किन्तु प्रत्यक्षादिभिः प्रमाणैः सिद्धं द्वैतं। तैः अन्यैः प्रमाणैः अद्वैतस्य शास्त्रेण प्रतिपाद्यमानस्य अद्वैतस्य बाधः कुतो न स्यात् इति कस्यचित् आशंका स्यात्। तत्र इदं समाधानमुच्यते एतेन। एतेन नाम पूर्वोक्तेनैव हेतुना। अद्वैतस्य फलवत्वापूर्वत्वादिनो वास्तवत्वेन इत्यर्थः। अद्वैतं फलवत् अपूर्वञ्च इत्यतः अद्वैतज्ञानस्य प्रामाण्यम् आधिक्यम् अधिकं वर्तते। नाम अद्वैतज्ञानं बलवद्भवति इत्यर्थः। यत् फलवत् अपूर्वं च भवति, अपूर्वं नाम प्रमाणान्तरैः अविदितं, तत् ज्ञानं तादृशं ज्ञानं बलवद्भवति। तस्मात् तस्य बाधः अन्यैः प्रमाणैः सिद्धेन द्वैतेन कर्तुं न शक्यते। अन्येन प्रमाणेन वा श्रुत्या अपि भासमानेन द्वैतेन कर्तुं न शक्यते। एतेन द्वैतज्ञानेन अद्वैतज्ञानस्य बाधः निरस्तः। प्रथमतः श्रुत्या नाम श्रुतौ यद्वैतं भासते, कर्मकाण्डे भासमानं यद्वैतं वर्तते, तेन अद्वैतज्ञानस्य बाधो भवति वा इति चेत् तत्तु न भवति। कुतः? अद्वैतज्ञानं बलवत्, तस्य फलवत्वात् अज्ञातत्वाच्च बलवद्भवति, तस्य प्राबल्यं वर्तते इत्यतः तस्य शौतेन द्वैताभासेन तस्य बाधो न भवितुमर्हति इत्यभिप्रायः। तथैव घटादिद्वैतज्ञानस्यापि अद्वैतसन्मात्रांशे अज्ञाते प्रामाण्याभ्युपगमाच्च। इदानीं प्रत्यक्षादिभिः प्रमाणैः प्रथमतः श्रुतौ प्रतिपादितस्य अद्वैतस्य श्रुतावेव भासमानेन द्वैतज्ञानेन बाधो न भवति इति पूर्वमुक्तम्। श्रुतौ अपि कर्मकाण्डे तु द्वैतं भासते एव। तथैव क्वचित् क्वचित् वेदान्ते अपि, यथा द्वा सुपर्णा सयुजा सखाया इत्यादीनि वाक्यानि सन्ति। ममैवांशो जीवलोके इति अद्यैव अस्माभिर्दृष्टम्। एतैः वाक्यैः अद्वैतस्य बाधो भवति वा इति चेत् न भवति। कुतः? अद्वैतमेव प्रबलं, बलवत्तरम्।
इत्यभिप्रायः। इदानीम् अन्यैः प्रमाणैः प्रत्यक्षादिभिः प्रमाणैः द्वैतं भासते तर्हि तैः प्रमाणैः यज्ञानमुदेति यद्वैतज्ञानमुदेति तेन ज्ञानेन अद्वैतज्ञानस्य बाधो भविष्यति वा इति चेत् तदपि न भवति इति इदानीम् उच्यते। कुतः घटादिद्वैतज्ञानस्य अपि अद्वैतसन्मात्रांशे अज्ञाते प्रामाण्याभ्युपगमाच्च प्रत्यक्षादिभिः प्रमाणैः यद्वैतज्ञानम् उदेति घटादिद्वैतज्ञानं घटादीनां यज्ञानम् उदेति तत्रापि कस्य प्रामाण्यं वर्तते इति प्रष्टव्यम्। तत्र द्वैतांशे प्रामाण्यं वर्तते वा उत सन्मात्रांशे प्रामाण्यं वर्तते वा। यथा घटः अस्माभिरनुभूयते, घटः वा पटो वा यत्किंचिदपि द्वैतविषयकं ज्ञानम् अस्माभिरनुभूयते, तत्र सर्वत्रापि अस्माभिः सत् अनुभूयते। सन्घटः सन्पटः इति सत्वं सन्मात्रम् अस्माभिः सर्वत्र अनुभूयते, सर्वस्मिन्नपि ज्ञाने अनुभूयते। तस्मादुच्यते यद्घटादिद्वैतज्ञानं वर्तते तत्र प्रामाण्यं कुत्रास्ति इति चिन्त्यमाने तत्र घटाद्यंशे नाम नामरूपांशे द्वैतांशे तस्य प्रामाण्यमेव नास्ति। किन्तु तस्य प्रामाण्यं कुत्र अस्ति इति चेत् सन्मात्रांशे प्रामाण्यम्, अद्वैतसन्मात्रांशे एव सर्वस्यापि ज्ञानस्य प्रामाण्यम्। प्रत्यक्षादीनामपि प्रमाणानां तत्रैव प्रामाण्यम् इत्यर्थः। तस्मात् यदा द्वैतांशे प्रत्यक्षादीनां प्रामाण्यमेव नास्ति तर्हि अद्वैतज्ञानस्य बाधः तैः कथं कर्तुं शक्यते इति बाधः न भवत्येव इत्यभिप्रायः। इदानीं द्वैतज्ञानस्य नाम प्रत्यक्षादीनां सन्मात्रांशे एव प्रामाण्यं, घटाद्यंशे प्रामाण्यं नास्ति इति कथं वक्तुं शक्यते इति चेत् तत्र विशेषणमुक्तम्। अज्ञाते यत् अज्ञातं तत्रैव ज्ञानस्य प्रामाण्यं भवितुमर्हति। अज्ञातं नाम अज्ञानस्य विषयः इत्यर्थः। यत् अज्ञानस्य विषयः, यः अज्ञानस्य विषयः सः एव वस्तुगत्या ज्ञानस्यापि विषयो भवितुमर्हति। तदेव स एव नियमः इदानीम् उच्यते। अत्र अज्ञाते इति पदम् अवधेयम्। तत् अज्ञाते इति पदं तत्र हेतुगर्भं विशेषणं भवति। अज्ञाते प्रामाण्याभ्युपगमात् अद्वैतसन्मात्रांशे प्रामाण्याभ्युपगमे हेतुः कः इति चेत् सः एव सन्मात्रांशः अज्ञातः इति। अज्ञाते इति पदं तत्र हेतुगर्भं विशेषणं। नाम सन्मात्रांशः एव तत्र वस्तुगत्या अज्ञातः।
अयमेव हेतुः तस्य अयं हेतुरेव इदानीम् उपपाद्यते। ज्ञानाज्ञानयोः समानाश्रयविषयत्वनियमात्। इदानीं कश्चन नियमः उच्यते। ज्ञान अज्ञानयोः समानाश्रयविषयत्वनियमात्। ज्ञानाज्ञानयोः समानाश्रयविषयत्वम् इत्ययं नियमः। नाम यः ज्ञानस्य आश्रयो भवति, ज्ञानस्य आश्रयः कः भवितुमर्हति इति चेत् यः अज्ञानस्य आश्रयः स्यात्। यः अज्ञानस्य आश्रयः सः एव ज्ञानस्यापि आश्रयो भवितुमर्हति। नाम यदि मम अज्ञानम् इत्युक्ते अहम् अज्ञानस्य आश्रयः, अहं न जानामि इति यदा वदामि तदा अहं तस्य अज्ञानस्य आश्रयः। अहं घटं न जानामि इति किञ्चित् वाक्यं वर्तते। अहं घटं न जानामि इत्यत्र घटविषयकम् अज्ञानमुच्यते, घटाज्ञानम्। घटाज्ञानस्य आश्रयः कः? अहम्, मम अज्ञानम्, अहं न जानामि। तदा ततः परं यदा घटज्ञानं जायते, मम घटज्ञानं जायते, तदा तस्य आश्रयः कः? घटज्ञानस्य आश्रयः अहमेव भवामि। अहं घटं जानामि इति चेत् घटज्ञानस्य आश्रयः अहम्। नाम यः अज्ञानस्य आश्रयः भवति सः एव ज्ञानस्यापि आश्रयो भवितुमर्हति इति। अज्ञानस्य आश्रयः एव ज्ञानस्यापि आश्रयो भवेत् इति एकः नियमस्य प्रथमो भागः। अपरम् अज्ञानस्य यः विषयः सः एव ज्ञानस्यापि विषयो भवेत् इति। यः अज्ञानस्य विषयः भवितुमर्हति सः एव ज्ञानस्यापि विषयो भवेत्। घटं न जानामि इत्यत्र घटः अज्ञानस्य विषयः। अहं सामान्यरूपेण वदामि, वेदान्तरीत्या तथा न भवति, किन्तु घटः अज्ञानस्य विषयः इत्युक्ते घटं जानामि इति चेत् ज्ञानस्य विषयः घटः। नाम यः कदाचित् अज्ञानस्य विषयो भवति सः एव ज्ञानस्यापि विषयो भवेत् इति। ज्ञानस्य अज्ञानज्ञानयोः विषयः अपि समानः स्यात्। यः अज्ञानस्य विषयो भवति सः एव ज्ञानस्यापि विषयो भवितुमर्हति इति अन्यः नियमः, नाम नियमस्य अपरो भागः। तस्मात् यदि कस्यचित् ज्ञानं भवेत्, कस्यचित् ज्ञानं नाम कश्चित् ज्ञानस्य विषयः भवति इत्युक्ते कः ज्ञानस्य विषयो भवितुमर्हति? यः अज्ञानस्य विषयो भवितुमर्हति। यः अज्ञानस्य विषयो भवितुमर्हति सः एव ज्ञानस्यापि विषयो भवितुमर्हति। एवं चेत् वस्तुगत्या अज्ञानस्य विषयः कः भवितुमर्हति? चैतन्यमेव, ब्रह्म एव अज्ञानस्य विषयो भवितुमर्हति। जडः कश्चन पदार्थः अज्ञानस्य विषयो न भवितुमर्हति। जडः अज्ञानस्य विषयो न भवति।
चैतन्यम् एव अज्ञानस्य विषयो भवति। इत्युक्ते ज्ञानम् अपि ज्ञानस्य विषयोऽपि कः भवेत्? चैतन्यमेव भवेत् इत्यभिप्रायः। अग्रे स्पष्टी भविष्यति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम ओम ओम।